हरि ओम मनो ज्योतिषुभतामाजस्य बृहस्पति जन्मिमन्तनो त्वरिषं जगुं समिमं दधातु विश्वे देवासह्यमादयन्तामो प्रदक्षिणाय नमः भूतनी सविता जनानां प्रतिदेनुमिवायते मुखासम्माजवायो प्रभयामुजियानाः प्रभानवः शिशतेनाकमक्षाशिषे स्वाहा भूतानं दिवो अर्जिं पृथिव्या वैश्वानरमृतया जातमनिम्मा कविकुलसम्राजमतिनिं जनानामासन्ना पात्रं जलयन्त देवाः शिखायोषिता वर्माणि ते वर्मणाक्षादयामि सोमद्वाराजामृतेनानुस्तामावुरोर्वर्गीयोर्वरुणस्ते कृणोतु जयन्तं त्वानुदेवामदन्तु कवचाय ॐ विश्वतक्षसुतपुरुषो ॐ विश्वतो बाहुरुदर्शुतदाता सम्बाहुभ्यां नमति सम्मदैत्या वा भूमि जनयन् देव एकः निसर्गायोषामानसो केतनये मानयायुक्यमानो गोकुमानो अशे कुलीरिकः मानो वीरानुद्रभामिनो बधीर्यमनः सन्ध्वा हवामहे अस्राय फट पत्रं गृहीत्वा ओं ध्याये नित्यं महेशं चन्द्रावसन्तं रत्नाकरभूषणाङ्गं परशुराभीत्यस्तं प्रसन्नं पद्मासीनं सुवन्तास्तमगुणयाकृतिं वदानं विश्वाद्यं विश्ववन्द्यं निखिलवैरं पञ्चवक्त्रं त्रिनेत्रं पार्वती पतये हर हर महादेव। ओम श्री गणेशाय नमः, श्री वेदपुरुषाय नमः, श्री सरस्वत्यै नमः। ओम मा गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे पशो ममायाहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिषु जगत्यनुषुपन्त्या सह बृहत्श्रेहा ककुसुजीभिः सम्यन्तद्वा सहदा जातकपदाशिवराजाशकपदाः विछन्दाजाशछन्दाः सूचीभिः संयन्तद्वा सहस्तोमाः छन्दसयावृतः स प्रमारिपयः सप्तदैव्याः पूर्वे तां बन्धामनुशरीरा अन्वालेभिरेर्यो नरस्मिन्नाजाग्रतो दूरमुदैति दैवं तदुसुतशतदैवैति दूरं गमं ज्योतिघां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मणिकिरोजमे क्रीडवन्त्रिविदधे कुधीराः जतपूर्वं यजमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु प्रज्ञानमुतचेतो धृतिशज्योतिरन्तरमृतं प्रजासु धृमानिर्ते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भव्यपरिगृहीतमृतेन सर्वं वाजेन जगतायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु तस्मिन् ऋचः सामजसुकुविजयश्रीसाराः सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिस्वानिमजन्मन्यन्ने नीयते भेषुभिर्वाजिन इवाहप्रतिशञ्जतजिरञ्जविषं तन्मे मनः शिवसङ्कल्पमस्तु ॐ माध्वदीरेखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतस्पृवाद्यधिशतसाङ्कुलं मा पुरुषै वेदगुं सर्वं भूतं वृषभाभ्यं मा उतामितुशेषानो जदन्येनातिरोहति एतावान् स महिमातो जायाश पूरुषः पादोश वृषभा भूतानि त्रिपादस्यामृतं दिवि त्रिपादो द्वौदयपुरुषः पादोश्रेयः भवत् पुनः ततो विगम्य ग्रामशासनालसने अभिततो विराट जायत विराजो अधिपूरुषः स जातो अव्यरिचतपश्चात् भूमिमतो पुरः समाजज्ञा सर्वहुतः समृतं मृगदाज्यं मा पशुचाचक्रे वायव्यानारण्याग्राम्याश्च ये तस्माद्भ्या सर्वहुतरिषः सामान्यजगिरे छन्दागुंसिजगिरे तस्मात् तस्मादजायत तस्मात् स्वा अजायन्त एके चोभया दतः गावो हरिगिरे तस्मात् तस्मात् जाता अजावयः तं यज्ञं वरैर्ब्रौचन् पुरुषं जातमृतः तेन देवा अयजन्त साध्यारिकयशये च पुरुषं व्यदतो हरिलाव्यकल्पयन्नामुखं किमस्यासीत् किं बाहो किमोरोपादाौ चेते ब्राह्मणो च मुखमाच
आसीत् बाहुराजन्यः कृतः गुरु तदशिर्द्वैष्यः पद्भ्याकुशूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुषप्राणसमुखादग्निरजायत नाभ्यायासीदन्तरिक्षगुं शेषणोद्यौः समवर्तताभ्यां भूमृदितः श्रोत्रा तथा लोकामगर्भयन्नायर्पुरुगेणः विघा देवाजिज्ञमतन्वता पसन्तो स्यासीदाजङ्ग्रेक्मैद्मः सरद्धभिः सता स्यासन् परिधयश्री शतसङ्गाः देवाजगजन्तन्वानामवतं पुरुगं पशुं वाचकेरजगमयदन्तदेवासानि धर्माणि प्रथमान्यासन्नादेहनाकं महिमानः सशन्तद्रपूर्वे साध्याः सन्ति देवाः समृताः पृथिवीरसात् विश्वकर्मणः समवर्तताग्रे विदतरूपमेति धर्मस्य देवतमाजानमुदे वेदाहमेतं पुरुषं महान्तमाद्यवर्णं तमसः परसातमेव विदित्वादिमृत्युमेति नान्यः वन्दा विजयनाय प्रजापतिशरतिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मै चतुर्भुवनानि विश्वायो देवे प्रयातपतिजो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनयन्तो देवा अग्रे तदब्रुवन्नानि स्वैवं ब्राह्मणो विद्यातस्य देवानसन्वदेशिष्यते लक्ष्मी शपन्यापहोरात्रे पार्श्वे नक्षत्राणि रूपमसि नव्यातं वायुसन्निगाढ मुम्मयिगाढ सर्वलोकं मयिगाढ मुम्मायासुहोषिषा नो वृषभो न भीमो घना घनः शोभणशरिकणीनां मा सङ्क्रन्दनो निमिगये कवीरः शतकुंसेना हरय साकमिन्द्रः सङ्क्रन्दनेन निमिगेण दृशुना दुर्गारेण दुचवनेन दृशुना तदिन्द्रेण जयत तदो नरैवतेन विष्णासैवसैः शनिगङ्गिर्वशी शकुंसृकासहित इन्द्रो गणेन शकुंसृकै सोमपापाहुसर्वदन्नामृतीताभिरसा बृहस्पतिर्वरिजीयारतेन क्षोहामित्रान्वपपादमानः प्रभञ्जन् सेनाः प्रविडो जुधाजयन्माकमेध्यवितारथानां मा फलविनाय सविरः प्रवीरः सहस्वान्वाजी सहमानवः अभिवीरो अभिस्वासहो जाजैत्रमिन्द्रमार्गोपिता गोत्रमिदं गोपिलं वज्रबाहुञ्जयन्तं प्रवीणन्तमोजसा इमकुं सजाता अनुवीरयत्वमिन्द्रकुं सकायो अनुशकुं नवत्वं मा अभिगोत्राणि सहस्रामानोदयो वीरः शतमन्यमिन्द्रः दुशवनः पृथनाकाटयोस्माककुं सेना अवतु प्रयुषु इन्द्रयासन्नेता बृहस्पतिदक्षिणाजितः पुरयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्सु ब्रह्मा इन्द्रस्य विष्णो वरुणजराज्ञया द्वितीयानां मरुता कुशलब्रह्मा महामनसां भुवनजमानां गोपो देवानां जयतामुदस्ताता उद्धरिकयमभवन्नायुधां सुनामाकानां मनाकुति पुत्रान्वाजिनां वाजिनाद्रसानां जयता जन्तुगोखाः अस्माकमिन्द्रः सुमृते कुवते कुस्माकं जायिकवस्ता जयन्तु अस्माकं वीरा उदरे भवन्तु स्वाहुदेवा अवताहवेकु अमीकान्तिकं प्रतिलोभयन्ति गृहाणां काण्डपे परेहि अभिप्रेणदन्तु गोकैरन्धेन मित्रास्तमसा सजन्तां मा अवसृता परापद सर्वे ब्रह्मसकुंसिते गच्छामित्रां प्रवृत्तमामीकां कञ्चलोषाः प्रेता जयता नर इन्द्रो वः सर्वजतुरा वः सन्तु वाहवो नादज्ञायता सदा सौजासेना मरुतः परे कामभेदिनोजसा स्वतमानादाङ्गुहतमसा प्रपदेन जतामे अन्यो अन्यन्न जानन्नाद्रवाणाः सम्पदन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिर्हरितिः सर्वजसु स्वाहा सर्वजसो मर्माणि ते मर्मणा चादयामि सोमस्वाराजाग्नेयामस्तां बाहुरवैरो भरते क्रीडोतु जयन्तं त्वां देवा मदन्तु ॐ मा विभाव्यभिवद सौम्यं मध्वायुक्तदजोतमः भव्योत्तमाः जो
विरशतुमना प्रजाः पुपोकपुरुधा विराजते उदयं जातवेदसन्देवं वहन्ति केतवा दशे विश्वाय सूर्यं माजेना पावकजतसा पुरण्यन्तं जनावनुतं वर्णपुष्ये दैव्यावदजो आगतगौरथेन सूर्यजामद्वारिजगौरमञ्जाते तं प्रदायं वेद सिद्धं देवानां मातं प्रदापुरभाविश्वदेवता ज्येष्ठदादिम्बरे कटकुलविजमा प्रतीचीनं मृजनन्दो हसे धुनिमा सुञ्जयन्तमनया सुमदसे अयं वेद श्रीर्वाजोतिजरायुवरसो विमाने इममपाकुसङ्गमे सूर्यशशनलब्रामतिवीर्यन्ते श्रन्देवानामुदगातनेकं च श्रुतश्रवणस्याग्नेः आप्राजा वा पृथिवी अन्तरिक्षकोशो च आत्मा जगत्सदुपजानैराविर्विदते सुशिविवानरः सविता देवयेतु अभियथा जुवानो मसदानो विश्वं जगद्वेदे मणिकाजतजलचर्गान्नुदगा अभिसूर्या सर्वन्तरिन्द्रदेवसे तरणिविसदर्शतो ज्योतिर्गजसूर्याश्वमाभासिनो जलं मातसूर्यदेवतां तन्महिमामध्याकतो विगतगो सञ्जवाराजते दैकायिकः सततामासंमेश्वरमैतं सूर्यो रूपाग्निर्तेजोरूपते अनन्तमन्यत सजवादः गृहान्यहरितः संवरन्ति ब्रह्मः सूर्यवडान्य महावसी महते सतो महिमा वर्षते दादेव महावसी प्रसूर्यवदा महावसी स्त्रादेव महावसी मनादेवानां सुजः पुरोहितो विज्योतिरदाभ्यम् आश्रायन्दैव सूर्यं विश्वेदिन्द्रसवजता वसूनि जाते जनमानवोजसा प्रतिभागन्नदीदिमा देवा उदिता सूर्यशनिरघुंहसः पीडिता निरोध्याता तन्नो मित्रो वरुणो मा महान्तामदितिः सिन्धुः पृथिवी उदजौः आकृते कनरसावृतमानो निवेशयन्नमृतं मद्यं च हिरण्येन सविता रथेन देवो याति गुणानि पश्यन्ना ॐ भूः ॐ भुवः ॐ स्वाहा ॐ नमस्ते रुद्रमन्यवहुतो दैकवे नमः बाहुभ्यामुदते नमः जाते वृषिवातनूरघोरा पापकाशिनी दयानतन्वा सन्तमया गिरिसन्ताभिजाकसे जाम्बिकुङ्गिरिसन्तहस्ते विवृतवे शिवाङ्गिरिदतां कुर्माहि पुंसे पुरुषं जगता शिवेन वचसा त्वा गिरिसाक्षावदामसि यथा नः सर्वमि जगते भगुं सुमना असता यवोचलधिवक्ता प्रथमो देव्योऽभिककायेन सर्वाञ्जं भयं सर्वाच जातु सान्यो धराचिः परासुवायसौ जताम्रो अरुणौ तमभ्रो सुमङ्गलः जय चैन पूरुद्रा अभितो दिशुश्रुताः सहस्रसो वैकाकुहेड ईमहे असौ चो वसपति नीलग्रीवो विरोहितः उतैनं गोपालसन्नदसन्नुतः सदृष्टो विडयाति नमो सुनीलग्रीवाय सहस्राक्षाय मेढुके अतो जेन शस्वानो अन्तेभ्यो करन्नमः प्रमुञ्च धन्वन्तुमयो राज्ञोर्जाम्बा जासते हसैकवः पराता भगवो पपा विजयं धनुः कपदिनो विशल्यो बाणवा भूतायने सन्नशजायिकवः पुरुषलिकं गतिः जाते हे तिर्मे दुष्टवहसे बभूवते धनुः तयास्मात् विशदसमयत्मया परिभुजा परिते धन्वनो हे तीर्ष्णामिषतुविशदः यतो दैकुलस्तवारे अस्मन्निदेहितम् अवध्यदुर्भगुंसाद्राजलदे कुले निषिद्धशल्यानां मुखा शिवो नः सुमना भवा नमस्यायुधाय नाथराय धृणवे उभाभ्यामुदते नमो बाहुभ्या तव धन्वने मानो महान्तमुतमानो अर्भकं मानौ चन्तमुतमानौ क्षितं मानो पधेः पितरं मोदमातरं मानः प्रियास्तन्वोर्धनीकः मानसो वेदनये मानहायुकिमानो गोकुमानो श्रीकुलीकः मानो वीरान्द्रभामिनो पदीरेवन्तः सदनुवाहवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमो ऋषेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सत्पिञ्जराय दुर्गीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो पुरुषाय व्याधिनेनानां पतये नमो नमो भवसे ते जगतां
पतये नमो नमो रुद्राय ददायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो भुवन्तये वायुसुताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय रक्षाणां पतये नमो नमो जयभोगाय ग्रन्थयते पतीनां पतये नमो नमः कृष्णाय तया धावते सुतानां पतये नमो नमः समानाय व्याधिनां पतये नमो नमो निकन्विणे कुवायस्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निकन्विणै पुजिमते रुसराणां पतये नमो नमः श्रीकारिभ्यो जिघाकुशदां पतये नमो नमो शिवभ्यो नतञ्जभ्यो वृन्दानां पतये नमः नमो श्रीगिरेगिरिशराय गुरुञ्चानां पतये नमो नमः धन्वाय विशवो नमो नमः धन्वानेभ्यः प्रतिदधाने विशवो नमो नमः आयुष्यो विशवो नमो नमो विशवो नमो नमः स्वभ्यो विशवो नमो नमः शयानेभ्यः शीले विशवो नमो नमः चतुर्थावत् विशवो नमो नमः सभाभ्यः सभापति विशवो नमो नमो श्रेभ्यो सपति विशवो नमो नमः व्याधिभ्यो विद्यन्ते विशवो नमो नमः गणाधिपति विशवो नमो नमो गणेभ्यो गणपति विशवो नमो नमो व्रातेभ्यो व्रातपति विशवो नमो नमो घृषेभ्यो घृषपति विशवो नमो नमो विरूपेभ्यो विषरूपे विशवो नमो नमः सेनाभ्यः सेनानि विशवो नमो नमो रतिभ्यो हरते विशवो नमो नमः शत्रुभ्यः संग्रहीतृ विशवो नमो नमो माध्यो हरते विशवो नमः नवशत्यो रथकारे विशवो नमो नमः कुलालेभ्यः कर्मारे विशवो नमो नमो निगाधेभ्यः पुण्यष्टे विशवो नमो नमः स्वभ्यो मृगै विशवो नमो नमः स्वभ्यासपति विशवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च कृतकेशाय च नमः सहस्राक्षाय च तन्मने च नमो गिरिजयाय च श्रीकाय च नमो मेधुतमाय च कुमते च नमो हर्षाय च वामनाय च नमो बृहते च परिवीयते च नमो घृताय च समृद्धे च नमो ग्राय च पद्माय च नमः सवे चार्याय च नमः शीघ्राय च शिव्याय च नमो भूर्याय च वसन्याय च नमो राधेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगर्भाय च नमो धरण्याय च बुद्ध्याय च नमः सोभ्याय च परिसजाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमो वर्याय च कल्याय च नमो कन्याय च रक्षाय च नमः सर्वाय च सर्वाय च नमः सुखेणाय च सुरताय च नमः सूराय च वधेतिने च नमो बिल्बिने च कवचिने च नमो वर्णिने च वरोधिने च नमः सुताय च सुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृढवे च प्रविशाय च नमो निखङ्गिणे च कुजिमते विलमति मेघवे चायुधने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च नमः काट्याय च लीप्याय च नमः गुण्याय च सस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो भीभ्याय च तप्याय च नमो भेभ्याय च विदुद्याय च नमो वर्ग्याय च वर्ग्याय च नमो वात्याय च रेक्व्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संगवे च वसुपतये च नमो उदाय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च नीयसे च नमो वृषेभ्यो हरिकेशेभ्यो नमस्काराय नमः संभवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च भाष्याय च नमः प्रसरणाय चोत्तरणाय च नमः शीर्षाय च कुल्याय च नमः शिव्याय च भेन्याय च नमः शिखर्याय च प्रभाजाय च नमः किकुशिनाय च षणाय च नमः कपिले च पुरस्ते च नमः हिरण्याय च हृदयाय च नमो
पुष्याय च पुष्ट्याय च नमः सर्प्याय च गेह्याय च नमो हृदयाय च निवेद्याय च नमः कार्याय च वरिष्ठाय च नमः सुख्याय च हृदयाय च नमः पाग्सव्याय च तस्याय च नमो लोप्याय च लप्याय च नमः उर्व्याय च सुर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उर्वराय च विनते च नमः विदते च प्रहितते च नमः नमो नमो वागिरिभ्यो देवानागुणदेभ्यो नमो विष्णुभ्यो नमो विष्णुभ्यो नमः निरतेभ्यः दापे अन्तस्मते दैनलोहिताय साम्प्रजानामेकामसो नामाभेर्मानो मोचनः किञ्चनामता इमारुद्राय तवसे कपतिं जयवीराय प्रवरामहे मतिः यथा समस्तपदे चतुर्पदे पुष्टं रामे अस्मिन्ननाथुरमायाते शिवानमो शिवाभर्वाः भेकली शिवारुद्रभेकली तयानो नृजीवसे परिणो रुद्रहेत वेणुपतिरे चतुर्मते अधायोः अवस्थिरा भगवतनुपमेव तोकायतनयाय विरामे दुतमशिवतमशिवो नः सुमना भव परमेव जयायुधन्निधाय कृतिं वसान आचर पिनाकं विकृतागये विकृतविलोहितनमस्ते अस्तु भगवाजासे दातृकुं हेतयों समन्विपवन्तु ताः सहस्राणि सहस्रशो बाहो समहेतयः तासामीशानो भगवः पराचीना मुखाकृतिरसङ्ख्याता सहस्राणि ये रुद्रादिभूम्यां माते काकुशधनुजनेव धन्वानि तन्मसि श्रीमहात्मवेन्तरिषे भवादिते काकुशधनुजनेव धन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठादिवगुं रुद्रावसृताः ते काकुशधनुजनेव धन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठाः सर्वायाः समाचराः ते काकुशधनुजनेव धन्वानि तन्मसि ये विचे कुशपिञ्जरा नीलग्रीवा विलोहिताः ते काकुशधनुजनेव धन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपतिनः ते काकुशधनुजनेव धन्वानि तन्मसि ये पतापतिरक्षाय ते काकुशधनुजनेव धन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रीकाहस्तानि गङ्गिणः ते काकुशधनुजनेव धन्वानि तन्मसि ये ने कुर्वन्ति पात्रे कुपिवदवजाना ते काकुशधनुजनेव धन्वानि तन्मसि जयितावन्त च भूयाकुशचतुरोद्रावचतुरे ते काकुशधनुजनेव धन्वानि तन्मसि नमो तुद्रेभ्यो जेति विजय कामरकमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दशमृति दशो दीर्घोद्वाः तेभ्यो नमो असुतेनो वन्तु तेनो मृडयन्तु ते जन्तिष्मो जनो जयितमे काञ्जं वेदमः नमो तुद्रेभ्यो जेति काम्बातैकवः तेभ्यो दश प्राचीर दश दक्षिणा दशमृति दशो दीर्घोद्वाः तेभ्यो नमो असुतेनो वन्तु तेनो मृडयन्तु ते जन्तिष्मो जनो जयितमे काञ्जं वेदमः नमो तुद्रेभ्यो पृथिव्याते कामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दशमृति दशो दीर्घोद्वाः तेभ्यो नमो असुतेनो वन्तु तेनो मृडयन्तु ते जन्तिष्मो जनो जयितमे काञ्जं वेदमः ॐ भुवा ॐ स्वाहा सोमव्रते तव मनसनो गुरुव्रतः प्रजावन्तः सजीमहि एकते दुर्भागः सहस्रामिकया तञ्जुगस्वाहैकते दुर्भागः कृते वधुः अवर्धमदीमजवदेवं त्र्यम्बकं यथानो वसुसृजानः श्रेयसृजतानो व्यवसाययात भेकजमसि भेकजङ्गवेशाय पुरुषाय भेकजं मा शुभं मेघाय मे त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृताता त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनाजितोर्मुक्षीयमामृतः एतते रुद्रावसन्तेन परो मूर्जवतोतिः अवततधन्वा पिनाकावसः पृथिवासा अहिपुंसन्नः शिवोतिः त्रायुगं च मदमेः कश्यपशत्रायुगं मा जदेवे पुत्रायुगं तन्नो असुत्रायुगं मा शिवो नामा शिवदिशिवे पिता नमस्ते असुमाहि पुंसीः निवृत्तयाम्यायुगेनाध्याय प्रजननाय राय शोकाय सुरजात्वाय सुभिर्जाय ॐ मा स्वाहा हरिको हृदये नासरिको हृदय
पते कृष्णाहृदये नभवञ्चक्रासनोमुद्नाभ्याभीषाणां मन्युना महादेवमन्तः परशुजेनो ग्रन्देवं परशुना वसिष्ठानो सिंहिणी पोस्याभ्यां मा उदर्लोहितेन मरुतो बलेन साध्याग्रमुदा भवस्य कण्टको नृत्यान्तः पाशव्यवहारेव चक्षपजपरतु पशुपतेः पुरी तदा लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुषेभ्यः स्वाहा स्नावभ्यः स्वाहा सभ्यः स्वाहा मज्भ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा प्रियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा विसृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेकजाय स्वाहा जमाय स्वाहा जगाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मध्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा ॐ वाज च मे प्रसव च मे प्रयति च मे प्रसिद्धि च मे धीति च मे क्रतु च मे स्वर च मे श्लोक च मे श्रव च मे श्रुति च मे ज्योति च मे स्वच्छ मे जनेन कर्मन्तां मा प्राण च मे पाद च मे व्यान च मे सुच मे चिदं च मयाधीतं च मे वाक् च मे मन च मे चक्षु च मे श्रोत्रं च मे दश च मे बलं च मे जनेन कर्मन्तां मा ओज च मे सहस्र मयात्मा च मे तनु च मे सर्व च मे वर्म च मे गानि च मे स्त्रीणि च मे परोगुणि च मे शरीराणि च मयायु च मे जरा च मे जनेन कर्मन्तां मा ज्येष्ठं च मयाधिपत्यं च मे मन्यु च मे भाम च मे मच मे भच मे जेमा च मे महिमा च मे परिमा च मे प्रतिमा च मे परिघिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धि च मे जनेन कर्मन्तां मा सत्यं च मे श्रद्धा च मे जग च मे धनं च मे विश्वं च मे महत् च मे क्रीडा च मे मोद च मे जातं च मे जनियमानं च मे सूक्तं च मे सुविदं च मे जनेन कर्मन्तां मारितं च मे मृतं च मे यशनं च मे नामय च मे जीवात् च मे दीर्घायुष्वं च मे नमिद्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुजिनं च मे जनेन कर्मन्तां मा जन्ता च मे धता च मे क्षेम च मे धृति च मे विश्वं च मे महत् च मे संवि च मे ज्ञात्रं च मे सु च मे प्रसु च मे क्षीरं च मे लय च मे जनेन कर्मन्तां मा सं च मे मय च मे प्रियं च मे नुकाम च मे काम च मे सौमन च मे भग च मे द्रविडं च मे भद्रं च मे श्रेय च मे वशीय च मे जस च मे जनेन कर्मन्तां मा ऊर्ज मे शून्यता च मे पय च मे रस च मे घृतं च मे मधु च मे सति च मे सपीति च मे कृति च मे वृद्धि च मे जैत्रं च महोदयं च मे जनेन कर्मन्तां मा रयि च मे राय च मे पुष्टं च मे पुषि च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे भूयवं च मे जितं च मे नं च मे सु च मे जनेन कर्मन्तां मा वित्तं च मे वेद्यं च मे भूतं च मे भविष च मे शुभं च मे सुपतियं च मरितं च मरिधि च मे कृतं च मे कृति च मे मधु च मे सुमति च मे जनेन कर्मन्तां मा प्रियय च मे जवाश्च मे माघाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे गवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जनेन कर्मन्तां मा च मे मृत्तिकाश्च मे गिरश्च मे पर्वताश्च मे सिकताश्च मे पार्श्वतश्च मे हिरण्यं च मे यच मे सामं च मे लोहं च मे शीशं च मे त्रपु च मे जनेन कर्मन्तां मा अभिचमयाप च मे वीरुधर्मौघय च मे कृषवज्या च मे ग्राम्या च मे पशवयारण्या च मे वितं च मे विधि च मे भूतं च मे भूत
पूतिशमे जपेन कुर्वन्ताम्मा वसुतमे वसतिशमे कर्म चमे सतिशमे सचमये मचमय्या चमे कतिशमे जनेन कुर्वन्ताम्मा अतिशमे इन्द्रशमे सोमशमे इन्द्रशमे सविता चमे इन्द्रशमे सरस्वती चमे इन्द्रशमे पूर्वा चमे इन्द्रशमे बृहस्पति चमे इन्द्रशमे जनेन कुर्वन्ताम्मा मित्रशमे इन्द्रशमे वरुण चमे इन्द्रशमे धाता चमे इन्द्रशमे दृष्टा चमे इन्द्रशमे मरुदशमे इन्द्रशमे विश्वे चमे देवा इन्द्रशमे जनेन कुर्वन्ताम्मा पृथिवी चमे इन्द्रशमे तरिक्षं चमे इन्द्रशमे द्यौक्षमे इन्द्रशमे समाशमे इन्द्रशमे नक्षत्राणि चमे इन्द्रशमे दशमे इन्द्रशमे जनेन कुर्वन्ताम्मा अकुंसु चमे रसिचमे प्राभ्यचमे अधिपति चमे उपाकुसुचमे त्रजाम चमे इन्द्रवायव चमे मैत्रा वरुण चमे आश्विन चमे प्रतिपसान चमे सुरचमे मन्ति चमे जनेन कुर्वन्ताम्मा आग्रय चमे वैश्वदेव चमे ध्रुव चमे वैश्वानर चमे इन्द्राग चमे महावैश्वदेव चमे मरुतोषीय चमे निकेवल्य चमे सावित्र चमे सारस्वत चमे पात्नीवत चमे आर्योजन चमे जनेन कुर्वन्ताम्मा सुत चमे चमसा चमे वायव्यानि चमे द्रोणकलश चमे ग्रामाण चमे धिकवणे चमे कूतल चमे आधवनीय चमे वेद चमे वरे चमे वरुद चमे स्वगाकार चमे जनेन कुर्वन्ताम्मा अग्नि चमे धर्म चमे कचमे सूर्य चमे प्राण चमे समेत चमे पृथिवी चमे दिति चमे जल चमे जौ चमे कुलयः सुतरयोजिष चमे जनेन कुर्वन्ताम्मा व्रतं चमे तव चमे तप चमे संवत्सर चमे होरात्रे उर्वशी बृहदन्तरे चमे जनेन कुर्वन्ताम्मा एका चमे त्रिशमे त्रिशमे पञ्चचमे पञ्चचमे शतचमे शतचमे नवचमे नवचम एकादशचम एकादशचमे त्रयोदशचमे त्रयोदशचमे पञ्चदशचमे पञ्चदशचमे सप्तदशचमे सप्तदशचमे नवदशचमे नवदशचम एकविंशतिचम एकविंशतिचमे त्रयोविंशतिचमे त्रयोविंशतिचमे पञ्चविंशतिचमे पञ्चविंशतिचमे सप्तविंशतिचमे सप्तविंशतिचमे नवविंशतिचमे नवविंशतिचम एकत्रिंशतिचम एकत्रिंशतिचमे त्रयत्रिंशतिचमे जनेन कुर्वन्ताम्मा चतुर्दशमे चौचमे चौचमे द्वादशचमे द्वादशचमे षोडशचमे षोडशचमे विंशतिचमे विंशतिचमे चतुर्विंशतिचमे चतुर्विंशतिचमे षाड्विंशतिचमे षाड्विंशतिचमे द्वात्रिंशतिचमे द्वात्रिंशतिचमे षट्त्रिंशतिचमे षट्त्रिंशतिचमे चत्वारिंशतिचमे चत्वारिंशतिचमे चतुश्चत्वारिंशतिचमे चतुश्चत्वारिंशतिचमे षट्चत्वारिंशतिचमे जनेन कुर्वन्ताम्मा त्रयविचमे त्रयविचमे द्वितीयवाचमे द्वितीयौहिचमे पञ्चाविचमे पञ्चाविचमे त्रिवशचमे त्रिवशचमे तृतीयवाचमे तृतीयौहिचमे जनेन कुर्वन्ताम्मा पञ्चवाचमे पञ्चौहिचमौचाचमे पशाचमरिकवचमे भेयचमे ऋणाचमे धेनुचमे जनेन कुर्वन्ताम्मा भाजाय स्वाहा वृषभाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा पशवे स्वाहा पतये स्वाहा हेमुखाय स्वाहा मुखाय वैनगुंसिनाय स्वाहा बीजगुंसिनाध्यायनाय स्वाहा न्याय भौमनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा यन्ते राणिताय जन्तासि जमनौ जयत्वा विठेत्वा प्रजानां स्वाधिपत्याय आयुजनेन कुर्वतां प्राणो जनेन कुर्वतां चक्षुजनेन कुर्वतां श्रोत्रं जनेन कुर्वतां वाक्जनेन कुर्वतां मनोजनेन कुर्वतां आत्मा जनेन कुर्वतां नमा जनेन कुर्वतां ज्योतिर्जनेन कुर्वतां कुशजनेन कुर्वतां पृष्ठं जनेन कुर्वतां जन्योजनेन कुर्वतां माहोचरचरचामच विहचरतन्तरं च स्वदेवागन्नामृताय भूमप्रजापते प्रजाय भूमभेट् स्वाहा उम्मारिचं वाचं प्रपदे मनोजगो प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे पागो जहासौ जो मयि प्राणापानौ जन्मे छिद्रं चक्षुगो हृदय च मनसो भातृर्णं बृहस्पतिर्मे ददातु सन्नो भवतु भुवनस्य नस्पति भूर्भुवः स्वाहा
कयान चित्रया भुवदूते सदा वृथा सका कया सदिष्टया वृथा कृत्वा सत्यो मदानाम कुलिशोम तदन्तरा दृढाचिता रुचे वसु अभिपुरः सखीनाम वैताषित्रीणाम शतं फलाचियुतभिः कया त्वन्नहुत्या प्रबन्धते प्रपन्ना कया सो परा इन्द्रो विसुतराजते सन्नो अदुदिपदे सञ्चतुपदे सन्नो मित्रः संवरुणः सन्नो पौत्रजमा सन्न इन्द्रो बृहस्पति सन्नो विष्णुक्रमः सन्नो भातः पवता कुसन्न सपतु सूर्यः सन्नः कैन्द्रदेवः पर्जन्यो हरिमर्कलो महानिजं भवन्तु नः शकुरात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणा रातव्या सन्न इन्द्रा पूगणा वाजसातो समिन्द्रा सोमा सुविताय संजोः सन्नो देवी रविषयापो भवन्तु पीतये संजो रविश्रवन्तु नः स्योना पृथिविनो भवानि शरा निवेशनी यच्छानः सर्वसुरताः आपो हिषामयो भुवसा न ऊर्जे दधात न महेरणाय चक्षसे यो वा शिवतमो रसतुल्यमानयसे अनः उषधीरिव मातरः तस्मा अरङ्गमामवोर्जशयाय जिन्वताय आपो जनयता चनः द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वाणि भूतानि समीक्षन्तां सर्वाणि भूतानि समीक्षे समीक्षामहे तृतीयते संदिशिव्या संयुक्ते संदिशिव्या सम्मा नमसे हरसे सोचिके नमसे असोचिके अन्याउते समपमनुहेतयः पावको समयगुं शिवो भव नमस्ते अतिविजिते नमस्ते तन्नवे नमस्ते भगवन्नसुततः स्वाहा समीहसे जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुमित्रियानयापवो कदयः सन्तु दुर्मित्रिया कृत्वै सन्तु जोष्मान् वेष्टिजं च भयन्तु मातचतुर्देव हितं पुरुषाश्रमुच्चतापटेम सरदः शतं जीवेम सरदः शतगुं शृणुयाम सरदः शतं ब्रूयाम सरदः शतमदीनाः स्याम सरदः शतं भूय सरदः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः भूगा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पति दधातु पयः पृथिव्यां पय ओषधि कुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रतिशः सन्तु मह्यं मा विष्णुरनाटमसि विष्णोः सुरेन्द्रो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवेत्वा निर्देवता पातो देवता सूर्यो देवता चन्द्रमा देवता बसवो देवता रुद्रा देवता विद्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता सोमो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाथ भवे भोस्मान् भोर्भुवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः खलविग्रहाय नमो खलविग्रहाय नमो बलाय नमः सर्वगुणाय नमः सर्वभूतनाय नमो मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते सर्वदेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः शिवो मा शिवो नाम शिवदेवा नमस्ते असुमामाय गुरुते निवृत्तयाम्यायुगेनाध्याय प्रजननाय शोकाय सुरजाद्वाय सुभिर्जाय विश्वादिदेव सवितुरितानि परासुवाय ध्वनं तन्नया सुवाद्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि काम्बाय कप्पेदानानुकूलसो यस्सामा सर्वे कामे वैनामे सर्वेदानानुकूलसेनाभिर्विन्दति यमिताभिषेकोऽस्तु शान्ति पुष्टि तुष्टिश्चास्तु। ओम
मनो ज्योतिर्गतां माजस्य बृहस्पतिः विमन्तरो दरिद्रजनगो समिमन्तधातु श्री देवासयमादयन्तामो प्रतिराज्याय नमः ओदग्निः समिदाजनानां प्रतिदेवमिवायते मुखा सम्वाचवा इव प्रयामुद्यानाः प्रभा नमः श्रुतेनाकमक्षा सुधे स्वाहा भूतानन्दिवो अर्धिं पृथिव्यां वैश्वानरमृतः जातं निर्माकविगुं समराजमते जनानामाचन्नापात्रञ्जनयन्त देवाः शिखाय कर्माणि ते कर्मणाख्यादयामि सोमस्वाराजामृतेनानुसम्मा गुरोर्भर्योर्भर्वते गृणोदयन्तन्त्वानुदेवामतन्तु कवचाय ओं विश्वतो मुखो विश्वतो बाहुतसुतासमाहुयान्तमनिसम्पदते जावा भूमि जनयन्ति वैकः नितर्त्यायुग्रामानतो केतनये मानयाय विमानो गोकुमानो स्वे पुरीरिका मानो वीरान्द्रभामिनो वधीरहुमन्दाय भट्टाय नित्यं महेशं चन्द्रावसन्तं रत्नाकल्पोजुराङ्गं परशुमृवाहेत्यं प्रसन्नं पद्मासीनं समन्तासुमणिरेत्यागिरिमकानं विश्वाद्यं विश्ववन्द्यं निखिलवयं पञ्चवक्त्रं त्रिनेत्राय तवते कामरदीने छायश्रीयाय प्रभरा महे मति यथा समासद्विपादे जातुकपादे वृषभा पुष्टाङ्ग्रामे असरे नानातुरामा अप्पार्वते पतये हर हस्ते जलं गृहीत्वा नेन रुद्राभिषेकाख्येन कर्मणा तेन श्री सांब सदाशिवकाशे विश्वेश्वर महामृत्युंजय स्वरूप स्फटिकेश्वर प्रियतां नमः।